सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्यमलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतिं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्च्यादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयासं पांसुं तव चरणपङ्खेरुहभवं विरञ्ची सञ्चिन्वन् विरचयति लोकान् विकलम्। वहत्येन शौरी कथमपि सहस्रेण शिरसां हरक्षङ्क्षुद्यैनं भजति भसितो दधूलन् विधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्ता मणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रां मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम्। शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वम् आराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमन्यत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुपुष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्त सामन्तो मलयमरुदायो धनरथः तथापेका सर्वं हिमगिरिसुते कामपि कृपाम् आपाङ्गात्ते लब्ध्वा जगदिदं मनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं तृणमपि दधाना करतलैः पुरस्तादास्तां न पुरमथितु अहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवती चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्त्वी त्वां धन्या कतिचन चिदानन्दलहरीं महिं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सरहसि पत्या विहरसे सुधाधारा सारै
चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसा अवाप्य स्वां भूमिं भुजगनिभमध्ययुष्टवलयं स्वामात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहृणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धं तव चरणकोणाः परिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरञ्चि प्रभृतयः यदा लोकोत्सुक्यात् अमरललनायान्ति मनसा तपोभिः दुष्प्रापम् अपि गिरीश सायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितम् अनुधावन्ति शतशः गलद्वेणुबन्धा कुचकलश विस्त्रस्तसिचया हठात्रुद्यात् काञ्चः विगलितदुकूला युवतयः छितौ 50 द्विसमधिकपञ्चाशदुदके हुताश्रे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि च 64 ये मयूखा तेषाम् अपयुपरि तव पादाम्बुजयुगम् सरज्जोत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सखिन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरी मधुरीणा फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचित् अरुणामेव भवतिं विरञ्ची प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिवाग्भिः विदधति सतां रञ्जनस्ममी सावित्रीर्भिर्वाचां शशिमणिशिलाभङ्ग रुचिभिः वशिन्यादिभिः त्वां सहजननी सञ्चिन्तयति यः सकरता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदन कमलामोद मधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्यद्वन् हरिणशालीननयना सहोर्वश्यावश्याः कति कति न गिरवाणगणिका मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य तदध हरार्धं ध्यायेद्यो हरमहिषिते मनमथ कलां ससद्य संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां किरन्ते मङ्गेभ्यः
किरणनिकुरम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्ठान् दृष्ट्यान् सुखयति सुधा धारसिरया तडिल्लेखा तन्वीं तपन शशि वैश्वानरमयीं निषण्णानां षण्णाम् अपयुपरि कमलानां तव कलां महापद्माटव्यां मृदुतमलमायेन मनसा महान्तः पश्यन्तः ददति परमानन्दलहरीं भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैवं त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदं त्वया ऋत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्केरितम् अभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवती रुद्राक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तरयति सदा पूर्वः सर्वं तदिदम् अनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन् मुकुलितकरोतं समुकुटः विरञ्ची पञ्चत्वं हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारे यस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गति प्रादक्षिण्य क्रमणमशनाद्याहुति विधिः प्रणाम संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्याय तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभय जरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालं यक्ष्वेलं कवलितवतः कालकलना न शम्भोतनमूलं तव जननी ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरकैटभमिदम् कटोरे कोठीरे स्खलसि जहिजम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने
तव परिजनोक्ति विजयते स्वदेहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रिनयतो महासंवर्ताग्निः विरचयति नीराजन विधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तसिद्धि प्रसव परतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैक घटना स्वतन्त्रं ते तन्त्रं चितितलम् अवातीतरदिदम् शिवशक्ति कामः चितिरथ रविश शीतकिरणः स्मरोहंसशक्रः तदनु च परामारहरयः अमीरिल्लेखाभिः तिसृभिः अवसानेषु घटितः भजन्ते वर्णास्ते तव जननी नामावयवताम् स्मरं योनिं लक्ष्मी त्रितयम् इदमादौ तव मनोः निधायेकै नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुवन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहं युगम् तवात्मानं मन्ये भगवती नवात्मानमनघम् अत शेषशेषी ययम् उभयो साधारणतया स्थितसम्बन्धो वां समरस परानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसी मरुतसारथिरसि त्वमापः त्वं भूमि त्वयि परिणतायां नहि परम् त्वमेवं स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभ्रिशे तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलत पार्श्वं परचिता यमाराध्यन् भक्त्या रविशशि शुचिनाम विषये निरालोके लोके निवसति हि भालोक भुवने विशुद्धौ ते शुद्ध स्फटिक विशदम व्योम जनकम् शिवं सेवे देवीम् अपि शिव समान व्यवसिताम् ययो कान्त्या यान्त्या शशिकिरण सारूप्य सरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदालापत् अष्टादशगुणित विद्या परिणति यदा दत्ते दोषात् गुणमखिलमदभ्यपय इव तव स्वधिष्ठाने हुतवहम् अधिष्ठाय निरतम् तमीडे संवरतम् जननी महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते
दयाद्रार्या दृष्टि शिशिरमुपचारं रचयति तडित्वन्तं शक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्ना परिणतेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् यवाधारे मूले सह समयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननी मत जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडेयाच्छाया चूरणशबलं चन्द्रशकलम् धनुषौ नासीरं किमति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नस्तुलितदलितेन्दिवरवनम् घनस्निग्धश्लक्षणं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटिविटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणी वहन्ति सिन्दूरं प्रबलकबरी भारतिमिर् द्विषां बृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् आरालै स्वाभाव्यात् अलिकलभसश्रीभिः अलकै परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहन चक्षुमधुलिह ललाटं लावण्यं द्युतिविमलम् आभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यास्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूति परिणमतिराकाहिमकर भुवौ भुग्ने किञ्चित् भुवन भयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकर रुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरकर गृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहासूते सव्यं तव नयनम् अकार्त्मकतया त्रियामां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टि दरदलित हेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवसनिशयो अन्तरचरिम् विशाला कल्याणी स्फुटरुचि अयोध्या कुवलही कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम्
अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गाराद्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननी दृष्टि सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्षामणि दधति पुराम्भेत्तु चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्रा धरपति कुलोत्तम सकलिके तवाकर्णाकृष्ट स्मरशर विलासम कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदं निशानदयिते पुनः षष्टुं देवान् द्रुहिण हरिरुद्रानौ परतान् रजसत्वं बिभ्र तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपति पराधीन हृदये दयामित्रै नेत्रै अरुणधवल श्यामरुचिभिः नदशोणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणानां तीर्थानाम् उपनयसि संवेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहु संतो धरणिधर राजन्यतनये त्वदुन्मेषा जातं जगदिदं अशेषं प्रलयतः परित्रातुं शङ्के परिहृत निमेषास तव दृश तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाशफरिकाः इयं च श्रीर्बद्ध चदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघट्य प्रविशति दृशाद्राधीयस्य दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने व्याहं यर्ये वासमकरनिपातो हिमकरः अरालं ते पाली युगलम् अगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानधिषणाम् स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मनमथरथम् यमारूहा ध्रुयति अवनिरथम् अर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्तिः
अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघा चलितशिरसः कुण्डलगणे झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलम् अस्माकमुचितम् वहन्त्यन्तर्मुक्ता शिशिकर निश्वास गलितम् समृद्ध्या यत्तासां बहिरपि च समुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदती दन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बं प्रतिफलनारागत अरुणितम् तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाज्जालं तव वदन चन्द्रस्य पिबतां चकोराणामासित् अतिरसतया चञ्चुजडिमा अतस्ते सीतांशो अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृत शिरस्त्रैकवचिभिः निवृत्तै चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रै शशि विशद कर्पूर शकला विलीयन्ते मातस् तव वदन ताम्बूल कबला विपञ्चा गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधु वचने तदीयैर्माधुर्ये अपलर्पिततन्त्री कलरवां निजावीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेन उदस्तं मुहुः अधरपानाकुलतया करग्राहं शम्भो मुखमुकुरवृन्तं गिरिसुते कथं कारं रूमं तव चुबुकम् औपम्यरहितं भुजाश्लेषा नित्यं पुरदमयतु कण्ठकवती तव ग्रीवा धत्ते मुखकमलनालश्रियम्मियं स्वतः श्वेता काला गुरुबहुलजम्बालमलिना मृणालीला नित्यं वहति यददोहारलतिका गले गले रेखातिस्रो गतिगमकगीतैकनिपुणे विवाह व्यानद्ध प्रगुणगुणसंख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवां त्रयाणानां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृदुवीनां तव भुजलतानां च तस्रिणां चतुर्भिः सौन्दर्यं
सरसिज भवस्तौति वदनै नकेभ्य सन्त्रस्यन् प्रथममथनात् अन्धकरिपो चतुर्णाशीर्षाणां समम अभयहस्तार्पण धिया नखानामुद्यौतै नवनलिनरागं विहसताम् कराणां ते कान्तिं कथय कथयाम कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्त कमलम् यदि क्रीडा लक्ष्मी चरणतललाक्षारस क्षणम् समं देवी स्कन्द द्विपवदन पीतस्तनयुगम् तवेदं न खेदं हरतु सततं प्रसनुतमुखम् यदालोक्य आशङ्का कुलितहृदयो हास्य जनका स्वकुम्भौ हेरम्ब परिमृशति हस्तेन झटिति अमूते वक्षौजो अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपति पताके मनसि नः पिबन्तौ तो यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदन कौञ्चदलनौ वहत्यम्बस्तम्भे रमदनुजकुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिः अमलां हारलतिकां कुचा भोगो बिम्बा धररुचिभिः अन्तशबिलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तमीव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारा परिवहति सारस्वतमिव दयावत्या दत्तं द्रविड शिशु आस्वाद्य तव यत कवीनां प्रौढानां मजनि कमनीय कवयिता हरक्रोधज्वाला वलिभिः अवलिढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्त्वां जानीते तव जननी रोमावलीरिति यदेतत्कालिन्दी तनुतर तरंगाकृति शिवे कृशे मध्ये किंचित जननी तव यद्भाति सुधियां विमर्दात् अन्योन्यं कुचकलशयो अन्तर्गतं तनु भूतं व्योम प्रविशदिव नाभिं कुहरिणीम् स्थिरो गंगावर्त स्तनमुकुल रोमावलीलता कलावालं कुंडं कुसुमशरतेजोहुत भुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयना नाम विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारी तिलकशनकै त्रुटयत इव चिरं ते मध्यस्थ त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नो भवति कुशलं शैलतनये कुचौ सद्य स्विद्यत् तटघटितकुर्पासभिदिरो कषन्तोदोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात्
अलमितीव लग्नन्तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिभीरिव गुरुत्वं विस्तारं क्षितिधरपति पार्वती निजात् नितम्बाताच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतिं नितम्ब प्राग्भार स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलिम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्यु प्रणति कठिनाभ्यां गिरिसुते विदिग्ये जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मान सुरमकुटशाणैकनिशितः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्यैतौ मातः शिरसि दयया देहि चरणो ययोपाद्यं पाथ पशुपति जटाजूटतटिनी ययो लाक्षालक्ष्मी अरुणहरिचूडामणिरुचि नमो वाकं ब्रूमो नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालत्तकवते असूयति अत्यन्तं यदभिहननाय स्पृहयते पशूनामीशान प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्र स्खलनमथ वैलक्ष्यनमितं ललाटे भरतारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृत उन्मूलितवता तुलाकोटिकाणैः किलकिलीतम् ईशान्यरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमती सुजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकरपुरतुलां कथं वा बाहुभ्याम् उपयमन काले पुरभिदा यदा ध्यायन्यस्तं दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरूणां दिव्यानां हसत इव चण्डीचरणौ फलानि स्वस्थेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनीशमहनाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशिम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबक सुभगे यातु चरणे निमज्जन्मज्जीव करणचरणः
षट्चरणताम् पदन्यास क्रीडा परिचयम् इवारब्धुमनसः स्खलन्तस्ते खेलम् भवन कलहंसां न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित छलाताक्ष आचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृत शिव स्वच्छच्छाया घटित कपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धि कुतुकम् अरालाकेशेषु प्रकृति सरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरुरुसीजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिद् अरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिकर्पूरै मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्त पुरमसि तत्त्वस्तव चरणयोः सपर्या मर्यादा तरल करुणानाम सुलभा तथा ये ते नीता शतमख मुखा सिद्धिमतुलां तव द्वारोपान्तस्तिभिः अणिमाद्याभिः अमराः कलत्रं वैधात्रं कति कति भजन्ते न कवय श्रियो देव्या को वा न भवति पतिकैरपि धनै महादेवं हित्वा तव सती सतीनामचरमे कुचाभ्यां मासंग कुरवकतरोरपि असुलभ गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हर सहचरीं मद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सिंह महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मात कथय कलितालत्तककररसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरसपतनो विहरते रते पातिव्रत्यं शिथिलयति रमयेण वपुषा चिरं जीवन्नेव क्षपितपशुपाश व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधि सुधासेतुश्चन्द्रो फलजललवैर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग विसतव जननी वाचां स्तुतिरियम्।